ब्रह्मवैवर्तपुराणं श्रीकृष्णजन्मखण्डः पञ्चाशीतितमोऽध्यायः। चतुर्वर्णानां भक्ष्यकथनं कर्मविपाकनिरूपणं च। नन्द उवाच वर्णानां च चतुर्णां च भक्ष्यं च साम्प्रतं विपाकं कर्मणां चैव सर्वेषां प्राणिनामपि कथयस्व महाभाग कारणानां च कारणं त्वत्तोऽन्यं कं च पृच्छामि नितान्तं सन्तमीश्वरम्। श्री भगवान् उवाच भक्ष्यं चतुर्णां च वर्णानां च यथोचितं वेदोक्तं श्रूयता तात सावधानं निशामय। अयपात्रे पयपानं गव्यं सिद्धान्नमेव च भ्रष्टादिकं पदुगुडं नालिकेरोदकं तथा फलं मूलं च यत्किञ्चित् अभक्षयम् अनुरब्रवीत् दग्धान्नं तप्तसौवीरम् अभक्ष्यं ब्रह्म निर्मितम् नालिकेरोदकं कांस्ये ताम्रपात्रे स्थितं मधु गव्यं च ताम्रपात्रस्थं सर्वं मद्यं घृतं विना ताम्रपात्रे पयपानम् उच्छिष्टे घृतभोजनं दुग्धं सलवणं चैव सद्यो गोमांसभक्षणम् अभक्ष्यं मधु मिक्षं च घृतं तैलं गुडं तथा आर्द्रकं गुडसंयुक्तम् अभक्ष्यं श्रुतिसम्मतम् पीतशेषजलं चैव माघे च मूलकं तथा जपादिकं च शयने सदा प्राज्ञः परित्यजेत्। द्वैर्भोजनं च दिवसे सन्ध्ययोः भोजनं तथा भक्ष्यं च रात्रिशेषे च ध्रुवं प्राज्ञः परित्यजेत्। पानीयं पायसं चूर्णं घृतं लवणमेव च स्वस्तिकं गुडकं चैव क्षीरं तक्रं तथा मधु हस्तादस्तगृहीतं च सद्यो गोमांसमेव च कर्पूरं रौप्यपात्रस्थम् अभक्ष्यं श्रुतिसम्मतम् परिवेशनकारी चेत् भोक्तारं स्पृशते यदि मभक्ष्यं च तदन्नं च सर्वेषामेव सम्मतम् नकुलानां गण्डकानां महिषाणां च पक्षिणां सर्पाणां शूकराणां च गर्दभानां विशेषतः मर्जाराणां शृगालानां कुक्कुटानां व्रजेश्वर व्याघ्राणामपि सिंहानां त्याज्यं मांसं नृणां सदा जलौकसां च नक्राणां गेधिकानां तथैव च मण्डूकानां कर्कटानां चुञ्चुकानां च निश्चितं गवां च चमरीणां च नक्कलो मांसभक्षणम्
हस्तीनां घोटकानां च नृणामेव च रक्षसाम् दंशश्च मशकश्चैव मशिका च पिपीलिका अन्येधां च निषिद्धानां लोके वेदे व्रजेश्वर वानराणां भल्लुकानां शरभानां तथैव च निषिद्धं मृगनाभीनां गर्दभानां च मांसकम् अभक्ष्यं महिषीणां च दुग्धं दधि घृतं तथा स्वस्तिकं च तथा तत्र विप्राणां नवनीतकम् मांसमुच्चै श्रवसकं तस्य दुग्धाधिकं तथा वर्णानां च चतुर्णां चाप्यभक्ष्यं च श्रुतौ श्रुतम् अभक्ष्यमार्द्रकं चैव सर्वेषां च रविर्दिने पर्युषितं चलं चान्नं विप्राणां दुग्धमेव च वर्णानां च चतुर्णां चाप्यवीरान्नस्य भक्षणम् तदन्नं च सुरातुल्यं गोमांसाधिकमेव च अवीरान्नं च यो भुङ्क्ते ब्राह्मणो ज्ञानदुर्बलः पितृदेवार्चनं तस्य निष्फलं मनोरब्रवीत् ब्रह्माणानां वैष्णवानाम् अभक्ष्यं तस्यमेव च इतरेषामभक्ष्यं च पञ्चपर्वसु निश्चितम् पितृदेवावशेषे च भक्ष्यं मांसं न दूतितम् पञ्चपर्वसु त्याज्यं च सर्वेषां मनोरब्रवीत् असंस्कृतं च लवणं तैलं चाभक्ष्यमेव च भक्ष्यं पवित्रं सर्वेषां व्यञ्जनं वह्नि संस्कृतम् एकहस्ते घृतं तोयम् अभक्ष्यं सर्वमुम्मतम् आविलं कृमियुक्तं च परिशुद्धं च निर्मलम् अभक्ष्यं ब्रह्माणानां च वैष्णवानां विशेषतः अनिवेद्यं हरेरेव यतीनां ब्रह्मचारिणां पिपीलिकामिश्रितं च मधुगव्यं गुडं तथा यत्किञ्चित् वस्तु वा तात न भक्ष्यं च श्रुतौ श्रुतम् पक्षिभक्ष्यं कीटभक्ष्यं श्रुद्धं पक्वः फलं तथा काकभक्ष्यमभक्ष्यं च सर्वेषां द्रव्यमेव च घृतपक्वं तैलपक्वं मिष्टान्नं शूद्रसंस्कृतम् अभक्ष्यं ब्राह्मणानां च शूद्रभक्ष्यं च पीटकम् सर्वेषामशुचीनां च जलमन्नं परित्यजेत् आशौचान्तात् परदिने शुद्धमेव न संशयः विपाकं कर्मणामेव दुष्करं श्रुतिसम्मतम् भक्ष्याभक्ष्यं च कथितं यथा ज्ञानं व्रजेश्वर क्रमाच्चतुर्षु वेदेषु चोक्तं मतचतुष्टयम् सर्वेषां सारभूतं च कथयामि पितशृणु
नाभुक्तं क्षीयते कर्म कल्पकोटिशतैरपि अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभम् तीर्थानां च सुराणां च सहायेन नृणामपि किञ्चित् भवति साहाय्यं कायव्यूहेन सर्वतः प्रायश्चित्तानि चीर्णानि निश्चितममत्पराङ्मुखम् न निष्पुणन्ति एतत् सुराकुम्भमिवापगाः प्रायश्चित्तेन पुण्येन न हि शुध्यन्ति मानवा सर्वारम्भेन वैश्येन्द्रदानेन योगतोऽपि वा शुभाशुभं च यत्कर्म विना भोगान्न चक्षयः भोगेन शुद्धिमाप्नोति ततो मुक्तिर्भवेन्नृणाम् न नष्टं दुष्कृतं कर्म सुकृतेन च कर्मणा न नष्टं सुकृतं कर्म कृतेन दुष्कृतेन च यज्ञेन तपसा वापि व्रतेनानशनेन च तीर्थस्नानेन दानेन जपेन नियमेन च भुवप्रदक्षिणेनैव पुराणश्रवणेन च उपदेणेन पुण्येन पूजया गुरुदेवयोः स्वधर्माचरणेनैवातिथीनां पूजनेन च ब्रह्मणां पूजनेनैव भोजनेन विशेषतः यद्दत्तमपि विप्राय तत्प्राप्तं पूर्णरूपतः बीजरूपं च तद्दानं क्षेत्ररूपं च ब्रह्मणः एकेन कर्मणा तत् स्वर्गं प्राप्नोति मानवः कर्मणा न हि मोक्षं च तदेव मम सेवया स्वर्गं च सुकृतेनैव नरकं दुष्कृतेन च व्याधिर्जन्म च योनौ च कुत्सिते च ततः शुचिः गोघ्नो यो ब्राह्मणानां च कामतश्चोपपातकी दन्दशोकत्वमाप्नोति गोलोमसमवर्षकम् सर्पेण भक्षितस्तेन वालयागरलस्य च तृषितो व्यथितश्चैव निराहारकृशोदरः ततः कुण्डात् समुत्थाय गौर्भवेल्लोमवर्षकम् ततः कुष्ठे च चाण्डालो वर्षलक्षं ततो नरः तदा भवेत् ब्राह्मणश्च कुण्ठयुक्तो हि कर्मणा भोजयित्वा विप्रलक्षं निर्व्याधिश्च भवेच्छुचिः अकामतस्तदर्थं च क्षत्रियस्यापि कामतः अकामतस्तदर्थं च तदर्थं च विशस्तथा तदर्थशूद्रगोघ्नश्च भुङ्क्ते पापं न संशयः प्रायश्चित्तेन शुद्धश्च भुङ्क्ते शेषं च कर्मणः अनुकल्पे चतुर्थं च पापं भुङ्क्ते न संशयः चतुर्गुणं च गोघ्नानां ब्राह्मणानां च पातकम् भुङ्क्ते पापं च ब्रह्मणो ब्राह्मणाश्चेतरोऽपि वा
क्रमेणानेन बोध्यं च कामतोऽपि वा प्रायश्चित्तं जन्म कर्म व्याधिरेव संशयः गोग्नो भवति गौश्चापि यावद्वर्ष च निश्चितम् चतुर्गुणं च तेषां च ब्रह्मज्ञो विकृमिर्भवेत् ततो भवति म्लेच्छश्च तावद्वर्ष चतुर्गुणम् ततश्चान्धो भवेत् विप्रः पूर्वेषां च चतुर्गुणम् ब्रह्मणानां चतुर्लक्षं भोजयित्वा शुचिर्भवेत् चक्षुष्मांश्च यशस्वी च भवेत् सोऽप्यतिपातकात् तीक्ष्णश्चतुर्णां वर्णानां वेदे सोऽप्यतिपातकी कालसूत्रं च प्राप्नोति स्त्रीलोमसमवर्षकम् भक्षितक्रमेण तत्र निराहारो व्यथायुतः ततो भवति लोके च तावद्वर्ष च पातके ततः पापी भवेत् सोऽपि यक्ष्मग्रस्तश्च कर्मणाम् वर्षाणां शतकं चैव विप्रलक्षं च भोजयेत् ततः शुद्धो ब्राह्मणश्च विद्वांस्तपसि संयतः किञ्चित् भुङ्क्ते पापशेषं स्वर्णदानाच्युचिर्भवेत् गर्भग्नश्च महापापी सम्प्राप्नोति शुनिमुखम् वर्षाणां शतकं चैव गोटकश्च भवेत् ध्रुवम् वर्षाणां शतकं चैव सूक्ष्मशस्त्रेण पीडितः ततः पापी भवेद्वैश्यो द्रव्ययुक्तो हि कमम्ना 50 वर्षपर्यन्तं स्वर्णदानात् भवेच्छुचिः ततः स्वकुलजातोऽपि निर्व्याधिर्ब्राह्मणः शुचिः ब्राह्मणक्षत्रियज्ञश्च क्षत्रियो वा विनारणात् तप्तशूलं च प्राप्नोति वर्षाणां च सहस्रकम् क्वथितं तप्तलोहेन चार्तनादं करोति च ततो भवेन्मत्तगजो वर्षाणां शतकं तथा ततो रक्तविकारी च शूद्रो वर्षशतं तथा गजदानेन मुक्तश्च व्याधितश्च ततो द्विजः वैश्यज्ञश्चापि वैश्यश्च शूद्रज्ञो वैश्य एव च वैश्यज्ञश्चापि शूद्रश्च समं पापं लभेत् ध्रुवम् कृमिकुण्डं च प्राप्नोति वर्षाणां शतकं तथा कृमिभिर्भक्षितो दुःखी किरातश्च भवेत् ततः वर्षाणां शतकं चैव कृमिव्याधिः समन्वितः ततो मन्दाग्नियुक्तश्च ब्राह्मणो दैन्यवान् व्रज 50 वर्षपर्यन्तं दुर्बलश्च कृशोदरः मुक्तिर्भवति युक्तेन तीर्थे चाश्वप्रधानतः शूद्रज्ञो ब्राह्मणश्चैव कामतोऽपि वा सावित्रे लक्षयाप्येन तदर्धेन शुचिर्भवेत् चतुर्वर्ण कुक्कुरग्नो ह्यभिषप्तश्च शम्भुना
वर्षाणां शतकं चैव प्राप्नोति रौरवं नरः ततो भवेत् कुक्कुलश्च वर्षाणामपि षोडश ततः शुद्धो भवेत् विप्रो भक्षितकुक्कुरेणैश्च गङ्गास्नानेन दानेन स्वर्णस्यापि भवेत् शुचिः मार्जारग्नश्चतुर्वर्णो गङ्गास्नानात् भवेत् शुचिः पिप्राय लवणं दत्त्वा षट्फलं च प्रमुच्यते हत्वा सर्पांश्चतुर्वर्णो मम पादेन चिह्नितान् ब्रह्महत्या चतुर्थं च पातकं च लभेत् ध्रुवम् हसिपत्रं च नरकं वर्षाणां शतकं तथा प्राप्नोति यातनायुक्तो विच्छिन्नस्तीक्ष्णधारया ततो भवति सर्पश्च डुण्डुभो वर्षपञ्चकम् नरेण ताडितो दुःखी मृत्योर्भवति पीडितः ततो भवेन्नरपापी ज्वरयुक्तो हि दुर्बलः वर्षाणां पञ्चकेनैव मृतो भवति कर्मणा अश्वघ्नश्च गजघ्नश्च चतुर्वर्णश्च पातकी वर्षाणां पञ्चकेनैव मृतो भवति कर्मणा ततो भवति हस्ती च गोटको वा व्रजेश्वर यावत् 20 वर्षाणि ततः शूद्रो भवेत् ध्रुवम् अहं कृते व्याधियुक्तो रौप्यदानेन मुच्यते ब्राह्मणानां च शतकं भोजयित्वा शुचिर्भवेत् क्षुद्रजन्तु वधेनैव क्षुद्रजन्तुर्भवेन्नरः वर्षाणां शतकं चैव क्षुद्रव्याधिं तरेत् ततः कृपाकार्या सता शश्वतहिंस्रेषु च जन्तुषु हिंसायां न हि दोषश्च हिंस्राणां च व्रजेश्वर अश्वत्थग्नश्चतुर्वर्णो ब्रह्महत्या चतुर्थकम् पापं च लभते तत् चासि पत्रं व्रजेत् ध्रुवम् सत्तीक्ष्णेनापि शस्त्रेण विच्छिन्नश्च दिवानिशं वर्षाणां शतकं चैव भुङ्क्ते परमयातनां ततो भवति वृक्षश्च शालमलिरह्वर्षलक्षकम् ततो भवति शूद्रश्च छिन्नाङ्गो व्याधिसंयुतः यावज्जीवनपर्यन्तं ततो विप्रो भवेत् ध्रुवम् व्रणव्याधिसमायुक्तो मुच्यते स्वर्णदानतः मिथ्या साक्ष्यप्रदाता च कृतघ्नोति कृतघ्नकः विश्वासघाती मित्रघ्नो विप्राणां धनहारकः शूद्रश्राद्धान्नभोजी च शूद्राणां शवदाहकः शूद्राणां सोपकारश्च वृषवाहः कपातकी धावको देवलश्चापि चैतेति पापिनस्तथा कुम्भीपाकं प्रयान्त एव
वर्षाणां च सहस्रकम् तत्रैव तप्ततैलेन सन्तप्तश्च दिवानिशम् नक्षितो व्यथितश्चैव सर्वाकारेण जन्तुना गृध्रकोटे सहस्राणि शतजन्मानि शूकरः श्वापदशतजन्मानि शूद्रो रोगे भवेत् ततः मन्दाग्निज्वरसंयुक्तः 50 वर्षकं तथा सुवर्णानां शतफलं दत्त्वा क्षुद्धो भवेत् ध्रुवम् चतुर्वर्णो वस्त्रहारी गव्यहारी च मानवः रौप्यमुक्तापहारी च शूद्रद्रव्यापहारकः वर्षाणां च सहस्रं च बकजातिर्भवेत् ध्रुवम् मूत्रकुण्डं च वै भुक्त्वा वर्षाणां शतकं तथा ततो भवेत् शूद्रजातिर्वर्षाणां शतकं व्रज कुष्ठव्याधि समायुक्तो गलितश्चैव पातकी ततो भवेत् ब्राह्मणश्च कुष्ठावशेष संयुतः स्वर्णषट्फलदानेन व्याधितो मुच्यते शुचिः शाकापहारकश्चैव फलापहारकस्तथा यक्षपृथिव्यां सम्भूतो लीलाद्रव्यापहारकः वर्षाणां शतकं चैव चाशपक्षी भवेत् ध्रुवम् ततो भवेत् कृष्णवर्णः शूद्रश्च भारते भुवि ततो भवेत् ब्राह्मणश्चाप्यधिकाङ्गोऽपि जन्मनि पुनर्जन्म द्विजो भूत्वा शुच्यते विप्रभोजनात् पक्वद्रव्यापहारी च पशुयोनिर्भवेत् ध्रुवम् यस्याण्डकोशो गन्धक्तः कस्तूरी यस्य नाम च सप्तजन्म मृगो भूत्वा ततो भवति गन्धकः जन्मैकं च ततः शूद्रो गलत्कुष्ठी च जन्मनि ततो रोगावशेषेण संयुतो ब्रह्मणः कृशः स्वर्णषट्फलदानेन मुच्यते नात्र संशयः धान्यापहारी दुःखी च कृपण सप्तजन्मसु विष्टाकुण्डं वर्षशतं सम्प्राप्य मुच्यते भिया स्वर्णापहारी कुष्ठी च मानवपतितो भवेत् स्वर्णदान प्रतिग्राही विट्कुण्डं च प्रयाति ततो वर्षशतं भुक्त्वा पुरीशं च दिवानिशं ततो व्याघ्रो भवेत् शूद्रो रक्तदोषेण संयुतः तज्जन्मपातकं भुक्त्वा ब्राह्मणस्य पुनर्भवेत् यदिरोषावयुक्तश्च मुच्यते स्वर्णदानतः अगम्यानां च गामी च पूर्वोक्तं रौरवं व्रजेत् कुम्भीपाकं महाघोरं वर्षाणां चाप्यसंख्यकम् ततो भवेत् पुंसलीनां योनीनां च कृमिस्तथा
वर्षाणां च सहस्रं च विक्रमिर्वर्षलक्षकम् पशुयोनिर्भवेत् तस्मात् च क्षुद्रजन्तवः ततो भवेन्म्लेच्छ जातिस्ततः शूद्राधमस्तदा ततो भवति विप्रश्च व्याधियुक्तो नपुंसकः पुनश्च ब्राह्मणो भूत्वा तीर्थपर्यटनेन च क्रमेण क्षुद्रो भवति वंशहीनश्च पातकात् भोजयित्वा विप्रलक्षं पुत्रं च लभते शुचिः मानवक्रोधयुक्तश्च गर्दभसप्तजन्मसु मानवकलहाविष्टः सप्तजन्मसु वायसः शालग्रामप्रतिग्राही कालसूत्रं व्रजध्रुवं वर्षाणां शतकं चैव सञ्जह्रीतो भवेत् ततः लोहचोरश्च निर्वशो मषिचोरश्च कोकिलः शुकोऽप्यञ्जनचोणश्च मिष्टचोरकृमिर्भवेत् विप्रद्वेषे गुरुद्वेषे शिरसां च कृमिर्भवेत् पुंश्चलीं कामिनीं तात भुक्त्वा च रौरवं व्रजेत् ततो व्रता क्रमिश्चैव वर्षाणां शतकं तथा ततोऽपि विधवा चैव वन्द्या च सप्तजन्मसु अस्पृश्य जातिहीना च छिन्ननासा भवेत् क्रमात् रक्तद्रव्यपाणी च रक्तदोषान्वितो भवेत् आचारहीनो यवनः कञ्जो भवति हिंसकः अदीक्षितो वंकरश्च दुष्टदर्शो च काणकः अहंकारी कर्णहीनो बधिरो वेदनिन्दकः वाक्यहर्ता च मूकश्च हिंसक केशहीनकः मिथ्यावादी श्मश्रुहीनो दुर्वाक्यो दन्तहीनकः जिह्वाहीन सत्यहारी दुष्टोऽप्यङ्गुलिहीनकः ग्रन्थापहारी मूर्खश्च व्याधियुक्तो भवेत् ध्रुवम् अश्वग्राही च तच्चौरो लालामूत्रं व्रजेदिति वर्षाणां च शतं चित्वा घोटकश्च भवेत् ध्रुवं गजचोरो गजग्राही विट्कुण्डे च सहस्रकं स्थित्वा वर्ष भवेदस्ति तत्पश्चात् वृषलो भवेत् अयज्ञे छागहन्ता च चागचोरप्रतिग्रही पूयकुण्डे वर्षशतं स्थित्वा चाण्डालतां व्रजेत् चागश्च वर्षपर्यन्तं तदा भवति मानवः शत्रुशस्त्रेणाच्छिन्नश्च तदा मुक्तो भवेद्विजः दत्तापहारी वाग्दानं कृत्वा पहरते पुनः स भवेन्म्लेच्छ योनौ च भुक्त्वा च नरकं व्रजेत् एकाकीमिष्टमश्नाति कालमूत्रं व्रजेत् ध्रुवम् तत्र वर्षशतं स्थित्वा प्रेदो वर्षसहस्रकं
तदा भवति जन्मैकं मक्षिका च पिपीलिका जन्मैकं भ्रमरस्यैव जन्मैकं मधुमक्षिका जन्मैकं वरलश्चैव जन्मैकं दंशयेव च जन्मैकं मशकश्चैव जन्मैकं पूतिकं स्मृतं जन्मैकं तल्पकीटश्च तदा शूद्रो भवेत् ध्रुवम् असद्बुद्धिर्व्याधियुक्तस्तदा मुक्तो भवेद्विजः तैलचोरस्तैलकारो मूर्ध्नि कीटस्त्रिजन्मकम् तदा भवेत् स्वर्णकारो जन्मैकं दुष्टमानसः विश्वैकनिपेकर्ता च भक्ष्मदादुर्धनं हरेत् तमःकुण्डे वर्षशतं स्थित्वा स्वर्णवनिक् भवेत् जन्मैकं च दराचारो जन्मैकं करणो भवेत् कायस्तेनोदरस्तेन मातुर्मासं न खादितं तत्र नास्ति कृपा तस्य दन्ताभावेन केवलम् स्वर्णकार स्वर्णवणिक् कायस्तश्च व्रजेश्वर नरेशो मध्ये ते धूर्ताः कृपाहीना महीतले हृदयं क्षुरधाराभं तेषां नास्ति च सादरम् शतेषु सज्जन कोऽपि कायस्थो नेतरौ च तौ सुबुद्धि शिवयुक्तश्च शास्त्रज्ञो धर्ममानसः न विश्वसेत्तेषु तात स्वात्मकल्याणहेतवे सीमापहारी दुष्टश्च भूमिचोरश्च हिंसकः भूमिदानापहारी च कालसूत्रं व्रजे ध्रुवम् षष्टिवर्षसहस्रामेक्षटत्पिवासार्धितस्थितः ततो पितानि नामानि इष्टायां जायते कृमिः ततो भवेद सच्चुद्रो जन्मैकं च ततः शुचिः तस्माज्ञाने सावधानं भवेत् प्राज्ञश्च यत्नतः रक्तवस्त्रापहारी च जन्मैकं रक्तकीटकः ततः शूद्रश्च जन्मैकं ततो विप्रो भवेच्छुचिः त्रिसन्ध्यहीनो विभ्रश्च प्रातःशायी च यो नरः सन्ध्याशायी दिवाशायी यज्ञसूत्रापहारकः अशुद्ध संध्याकारी च वेदांगनिंदकः तद्विरुद्ध स्वर्गमार्गस्त्रिजन्म पतितो द्विजः यशूद्रो ब्राह्मणिगामी कुंभीपाके व्रजे ध्रुवम् वर्षाणां च 3,00,000 च पच्यते तत्र पीडितः देवानिशं प्रदग्धश्च तप्ततैले च दारुणे ततो भवेत् योनिकीटः पुंशलेनां च पातकी 60 वर्षसहस्राणि चाहारं तस्य तन्मलं ततो भवति चाण्डालो जन्मलक्षं क्रमेण च ततः शूद्रो गलत्कुष्ठे जन्मैकं च ततः शुचिः
सोऽपि विप्रोऽध्यादिशेषस्तीर्थपर्यटनाशुचिः असच्चोद्रश्च भवति सुस्थाने सूरपूजिते दत्त्वा देवाय नैवेद्यम् अपवित्रं च मानवः सकेशं पार्थिवं लिङ्गं सम्पूज्य यवनो भवेत् दुर्बलेन भवेदन्धः कुत्सितेन च कुत्सतिः अङ्गहीनो दरिद्रश्च व्याधियुक्तश्च मानवः अश्रद्धया च निर्माणे निर्माणसदृशं फलम् मृद्भस्मघोषकृत्विण्डैस्तथा वालुकयापि वा कृत्वा लिङ्गं सकृत्पूज्य वसेत्कल्पायुषं दिवि ततो भवति विप्रश्च महाब्रज्ञश्च भूमिमान् राजा भवेत् भारते च लिङ्गानां शतपूजनात् सहस्रपूजनात् सोऽपि लभते निश्चितं फलम् स्थित्वा च सुचिरं स्वर्गे राजेन्द्रो भारते भवेत् अयुते च तदीशश्च लक्ष्ये च पृथिवीश्वरः पूजने चाति भक्त्या चाप्यतिरिक्तं फलं लभेत् तीर्थस्नानेन दानेन विप्राणां भोजनेन च नारायणार्चया चैव विप्रजातिश्च कर्मणा अतिरिक्तेन तपसा पण्डितो ब्राह्मणो भवेत् पंडितो ब्राह्मणश्चैव वैष्णवश्च जितेन्द्रियः अनेक जन्म पुण्येन जायते भारते भुवि तस्यान्ध्रिस्पर्शनेनैव सद्य पूता वसुन्धरा तीर्था कुर्वन्ति तीर्थानि जीवन्मुक्ताश्च वैष्णवाः स्वपुंसां च सहस्रं च पुनन्तीति श्रुतौ श्रुतम् पापेन वैद्यजन्मैव दुश्चिकित्सोऽपि ब्राह्मणः दुश्चिकित्सस्तथा वैद्यो व्यालग्राहित्रिजन्मसु अतिक्रूरो दुराचारो द्वेष्टा च सुरविप्रयोः स भवेत् कुटिलव्यालो वर्षाणां च सहस्रकम् पुंशलीलम्पटानां च द्वितीया कामिनी व्रज कालमूत्रे वर्षशतं स्थित्वा च गोधिका भवेत् जन्मैकं गोधिका भूत्वा हरिणश्च त्रिजन्मसु जन्मैकं महिषश्चैव जन्मैकं भल्लुको भवेत् जन्मैकं गण्डकश्चैव शृगालश्च त्रिजन्मसु परकीयत्तडागं च लुप्त्वा सस्यं ददाति च स भवेन्नक्रजातिश्च कच्छपश्च त्रिजन्मसु वृतामांसं च यो भुङ्क्ते मत्स्यलुब्धश्च ब्राह्मणः भुङ्क्ते मांसमदत्तं च सप्मीनश्च मृगो भवेत् वर्षाणां च सहस्रं च तात भुक्त्वा च किल्बिषम् कर्मभोगाचुचिर्भूत्वा स पुनर्ब्राह्मणो भवेत्
एकादशी विहीनश्च ब्राह्मणपतितो भवेत्। भक्ष्यस्य द्विगुणं दत्त्वा तेन पापेन मुच्यते। मम जन्मदिने चैव यो भुङ्क्ते मानवोधमः त्रैलोक्यजनितं पापं सोऽपि भुङ्क्ते न संशयः। भुक्त्वा च नरकं सर्वं पश्चाच्चण्डालतां व्रजेत्। एवं च शिवरात्रौ च श्रीरामनवमी दिने उपवासाः समर्थश्च हविष्यान्नं समाचरेत्। ततो शक्तो दुर्बलश्च भोजयेत् ब्राह्मणानपि कृत्वा महोत्सवं पुण्यं मदीयं पातकाशुचिः। तस्मात् यत्नेन कर्तव्यं नाम संकीर्तनं मम। कृद्रकोटिसहस्राणि शतजन्मानि सुकरः श्वापदशतजन्मानि कुह्वां च निशि भोजनात्। अदीक्षितो द्विजश्चैव शङ्कश्चिल्लशुको भवेत्। अनुद्वाहि द्विजश्चैव राजहंसो भवेत् ध्रुवम्। चित्रवस्त्रापहारी च मयूरश्च त्रिजन्मसु। तेजपत्रापहारी च भवेत् कारण्डवश्चिरम्। सुराणां प्रतिमा चोरोऽप्यन्धश्च सप्तजन्मसु। दरिद्रो व्याधियुक्तश्च बधिरश्चापि कुब्जकः। स्त्रीतैलमधुमांसानि रवौ वा पञ्चपर्वसु। सेवते यो महामूढो वज्रदंष्ट्रं व्रजे ध्रुवम्। पातके दुःखितस्तत्र वर्षाणां च सहस्रकम्। ततो भवति म्लेच्छश्च चाण्डाल सप्तजन्मसु। व्यावियुक्तस्ततः शूद्रो ब्राह्मणश्च ततः शुचिः। तस्मात् यत्नान्न भोक्तव्यं भारते धर्मभीरुणा। ब्राह्मणं च सुरं दृष्ट्वा नन्नमेद्यो नराधमः। यावज्जीवनपर्यन्तम् अशुचिर्यवनो भवेत्। अभ्युत्थानं न कुरुते दृष्ट्वा चागत ब्राह्मणम्। स भवेत् ब्रह्मघाती च सप्तजन्मसु निश्चितम्। शिवद्वेषी कुक्कुटश्च देवलसप्तजन्ममु। पितृदेवाञ्चनं हन्ति वेदोक्तं ज्ञानदुर्बलः। स याति नरमं पापे वर्षाणां च सहस्रकम्। ततश्च रौरवं भुक्त्वा तीर्थकाकस्त्रिजन्मसु। त्रिजन्मसु शृगालश्च तीर्थे भुङ्क्ते शवं व्रज। त्रिजन्मसु भवेत् सोऽपि तीर्थेषु शवरक्षकः। शवानां करमादत्ते कर्मणा कृतपातकी। नित्यं सुरार्चनं कृत्वा दम्भिको ज्ञानदुर्बलः। गुरुं च नार्चयेत् भक्त्या तस्मै नान्नं ददाति यः। स भवेत् लोदुके देवशापेन पातके। नित्यं सुरार्चनं कृत्वा दम्भिको ज्ञानदुर्बलः। पूजाफलं न लभते देवद्रोही स दारुपाः।
दीपनिर्वाणकर्ता च कद्योल सप्तजन्मसु अतीव मत्स्य लब्धश्चाप्यनैवेद्यं च खादति सब्भवेन्मत्स्य रङ्गश्च मार्जरी सप्तजन्मसु गोणीहर्ता कपोतश्च मालाहर्ता विहङ्गमः चटको धान्यचोरश्च मांसचोरश्च कुञ्जरः कविप्रहर्ता विदुषां माण्ड्रक सप्तजन्मसु असत्कविर्ग्रामविप्रो नकुल सप्तजन्मसु कुष्टि भवेच्च जन्मैकं कृकलाशस्त्रीजन्मसु जन्मैकं वरलश्चैव ततो वृक्षपिपीलिका ततः शूद्रश्च वैश्यश्च क्षत्रियो ब्राह्मणस्तथा कन्या विक्रयकारी च चतुर्वर्णो हि मानवः सद्य प्रयाति तामिश्रं यावच्चन्द्रदिवाकरो ततो भवति व्याधश्च मांसविक्रयकारकः ततो व्याधिर्भवेत् पश्चात् यो यथा पूर्वजन्मनि मन्नाम विक्रये विप्रो न हि मुक्तो भवेत् ध्रुवम् मृत्युलोके च मन्नाम स्मृतिमात्रं न विद्यते पश्चात् भवेत् स गोयोनौ जन्मैकं ज्ञानदुर्बलः ततश्चागस्ततो मेषो महिष सप्तजन्मसु महाचक्री च कुटिलो धर्महीनस्तु मानवः जन्मैकं तैलकारश्च कुम्भकालस्तथैव च मिथ्याकलङ्कवक्ता च देवब्राह्मणनिन्दकः सब्भवेत् स्वर्णकारश्च रजक सप्तजन्मसु ब्राह्मणक्षत्रविक्षुद्राः कुत्सिता शौचवर्जिताः जन्म तेषां लेचयोनौ वर्षाणामयूतं तथा अतीव कामिनी लुब्धः कामुकस्त्रीरतः सदा यक्ष्मग्रस्तो भवेत् सद्यः परत्रापि न पुंसकः कामतो योषितां श्रोणे स्तनास्येयश्च पश्यति सब्भवेत् दृष्टिहीनश्च परत्रापि न पुंसकः विप्रोभिचारकर्ता च हिंसको ज्ञानदुर्बलः यात्येवमन्दतामिश्रं वर्षाणामयूतं तथा तदा भवति दैवज्ञोऽप्यग्रदानी च दुर्मतिः ततः शूद्रो भवेद्विप्रो भोगेन कर्मणस्तथा शास्त्रज्ञाता च दैवज्ञो मिथ्या वदति लोभतः सब्भवेच्च ध्रुवं ज्येष्ठे वानर सप्तजन्मसु अनेकजन्म तपसा भारते ब्राह्मणो भवेत् सुबुद्धिरति धर्मिष्ठो धर्महीनश्च पातकी स्वधर्मनिरतो विप्रः परमाच हुताशनात् पवित्रश्चाति तेजस्वी तस्मद्भीतासुरा सदा नदीषु च यथा गंगा तीर्थेषु पुष्करं यथा पुरेषु च यथा काशी यथा ज्ञानिषु शंकरः
शास्त्रेषु च यथा वेदा यथा श्वत्तश्च पादपे मम पूजा तपस्यासु व्रतेष्वनशनं यथा तथा जातिषु सर्वासु ब्राह्मणा श्रेष्ठ एव च विप्रणदेषु तीर्थानि पुण्यानि च व्रतानि च विप्रपादरज शुद्धं पापव्याधिविमर्दनम् शुभाशीर्वचनं तेषां सर्वकल्याणकारणम् एतत्ते कथितं तात विपाककर्मणामहो यथा श्रुतं यथा ज्ञातं तदशेषं निर्णामय श्रुत्वा धर्मविपाकं च वाचकाय सुवर्णकम् दद्यात् तस्मै च रौप्यं च वस्त्रं ताम्बूलमेव च सुवर्णशतकं दद्यात् सद्यो देहि च गोकुलम् रौप्यं वस्त्रं च ताम्बूलं मत्प्रीत्या ब्राह्मणाय च। इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे उत्तरार्धे नारायण नारद संवादे भगवन्नन्द संवादो नाम 85तमोऽध्यायः।